भगवते वासुदेवाय। मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वीपतिमिङ्गितकोविदा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुं विश्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं दम्भं च द्वेषं लोभमघं मदम् अप्रमत्तोऽद्यता नित्यं तेजीयां समतोषयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रतां दैवाद्गरीयसपत्युराशासानां महाशिषः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितः कृपया ब्रवीत्। कर्दम उवाच तुष्टोऽहमद्य तव मानविमानदाया शुश्रूषया परमया परया च भक्त्या यो देहि नामयमतीव सुहृत्स्वदेहो नावेक्षितः समुचितः क्षपितुं मदर्थे ये मे स्वधर्मनिरतस्य तपः समाधिविद्यात्मयोगविजिता भगवत्प्रसादाः तानेव ते मदनुसेवनया वरुद्धान् दृष्टिं प्रपश्य वितराम्यभयानशोकान्। अन्ये पुनर्भगवतो भ्रुव उद्विजृम्भ बिभ्रंशितार्थरचनाः किमुरुक्रमस्य सिद्धासि भुङ्क्ष्व विभवान् निजधर्मदोहान् दिव्यान् नरैर्दुरधिगान् नृपविक्रियाभिः एवं ब्रुवाणमबलाखिलयोगमाया विद्याविचक्षणमवेक्ष्य गताधिरासीत् सम्प्रश्रयप्रणयविह्वलया गिरेशद्व्रीडावलोकविलसद्धसिताननाः। देवहूतिरुवाच राद्धं वतद्विजवृषैतदमोघयोगमायाधिपे त्वयि विभो तदवैमि भर्तः यस्तेऽभ्यधायि समयः सकृदङ्गसङ्गो भूयाद्गरीयसि गुणः प्रसवः सतीनाम् तत्रेति कृत्यमुपशिक्ष यथोपदेशं येनैष मे कर्षितोऽतिरिरंसयात्मा सिद्ध्येत ते कृतमनो भवधर्षिताया दीनस्तदीश भवनं सदृशं विचक्ष्व। मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्दमो योगमास्थितः विमानं कामगं क्षत्तस्तर्ह्येवाविरचीकरत् सर्वकामदुघं दिव्यं सर्वरत्नसमन्वितं सर्वर्ध्युपजयोधर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिः पताकाभिर्विचित्राभिरलङ्कृतम् स्रग्भिर्विचित्रमाल्याभिर्मञ्जुषिञ्जत्षडङ्घ्रिभिः दुकूलक्षौमकौशेजैर्नानावस्त्रैर्विराजितम् उपर्युपरि विन्यस्तनिलयेषु पृथक् पृथक् क्षिप्तैः कशुपुभिः कान्तं पर्यङ्कव्यजनासनैः तत्र तत्र विनिक्षिप्तनानाशिल्पोपशोभितम् महामरकतस्थल्याजुष्टं विद्रुमवेदिभिः द्वास्सु विद्रुमदेहल्याभातं वज्रकपाटवत् शिखरेष्विन्द्रनीलेषु हेमकुम्भैरधिश्रितम् चक्षुष्मत्पद्मरागाग्रैर्वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैर्महार्हैर्हेमतोरणैः हंसपारावतव्रातैस्तत्र तत्र निकूजितं कृत्रिमान्मन्यमानैः स्वानधिरुह्याधिरुह्य च विहारस्थानविश्रामसंवेशप्राङ्गणाजिरैः यथोपजोषं रचितैर्विस्मापनमिवात्मनः ईदृगृहं तत्पश्यन्तीन्नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञप्रावोचत्कर्दमस्वयं निमज्यास्मिन् हृदेभीरुविमानमिदमारुह इदं शुक्लकृतं तीर्थमाशिषाञ्जापकं नृणाम् सा तद्भर्तुः समादाय वचः कुवलये क्षणा सरजं बिभ्रति वासो वेणीभूतांश्च मूर्धजान्
अङ्गञ्च मलपङ्केन सञ्छन्नं शबलस्तनम् आविवेश सरस्वत्याः सरशिवजलाशयम् सान्तः सरसिवेश्वस्थाः शतानि दशकन्यकाः सर्वाः किशोरवयसो ददर्शोत्पलगन्धयः तान् दृष्ट्वा सहसोत्थाय प्रोचुः प्राञ्जलयस्त्रियः वयं कर्मकरीस्तुभ्यं साधिनः करवाम किम् स्नानेन तां महार्हेण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने ददुरस्यै च मानदाः भूषणानि परार्ध्यानि वरीयां सिद्ध्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृतासवम् अथादर्शे स्वमात्मानं स्रग्विणं विरजाम्बरम् विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानितं स्नातं कृतशिरस्नानं सर्वाभरणभूषितं निष्कग्रीवं वलजिनं कूजत्काञ्चननोपुरं श्रोण्योरध्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हारेण च महार्हेण रुचकेन च भूषितम् सुदता शुभ्रुवाश्लक्ष्णस्निग्धापाङ्गेन चक्षुषा पद्मकोशस्पृधा नीलैरलकैश्चलसन्मुखम् यदा सस्मार ऋषभमृषीणान्दजितं पतिं तत्र चास्ते सहस्त्रीभिर्यत्रास्ते स प्रजापतिः भर्तुः पुरस्तादात्मानं स्त्रीसहस्रवृतं तदा निशाम्य तद्योगगतिं संशयं प्रत्यपद्यत सतां कृतमलस्नानां विभ्राजन्तेमपूर्ववत् आत्मनो बिभ्रतें रूपं संवीतरुचिरस्तने विद्याधरी सहस्रेण सेव्यमानां सुवाससं जातभावो विमानं तदारोहयदमित्रहन् तस्मिन्नलुप्तमहिमा प्रियजानुरक्तो विद्याधरीभिरुपचीर्णवपुर्विमाने बभ्राज उत्कचकुमुद्गणवानपीच्यस्ताराभिरावृत इवोडुपतिर्नभस्थः तेनाष्टलोकपविहारकुलाचलेन्द्रद्रोणीष्वनङ्गसखमारुतसौभगासु सिद्धैर्नुतोद्युधुनिपातशिवस्वनासु रेमे चिरन्धनदवल्ललनावरूधी वैश्रम्भके सुरसने नन्दने पुष्पभद्रके मानसे चैत्ररथे च सरेमे रामजारतः भ्राजिष्णुना विमानेन कामगेन महीयसा वैमानिकानत्यशेतचरन् लोकान् यथानिलः किं दुरापादनं तेषां पुंसामुद्दामचेतसां यैराश्रितस्तीर्थपदश्चरणो व्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्न्यै यावान् स्वसंस्थया बह्वाश्चर्यं महायोगी स्वाश्रमाजन्यवर्तत विभज्य नवधात्मानं मानवीं सुरतोत्सुकां रामान् निरमयन् रेमे वर्षपूगान् मुहूर्तवद तस्मिन् विमान उत्कृष्टां शय्यां रतिकरीं श्रितां न चाबुध्यत तं कालं पत्यापेच्येन सङ्गता एवं योगानुभावेन दम्पत्यो रममाणयोः शतं यतीयुः शरदः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्तां भावयन्नात्मनात्मवित् नोधाविधाय रूपं स्वं सर्वसङ्कल्पविद्विभुः अतः सा सुषुवे सद्यो देवहूतिस्त्रियः प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्योषति सती स्मयमाना विक्लवेन हृदयेन विदूयता लिखन्त्यधोमुखी भूमिं पदानखमणिश्रिया उवाच ललितां वाचन्निरुध्याश्रुकलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यमुपोवाह प्रतिश्रुतम् अथापि मे प्रपन्नाया अभयं दातुमर्हसि ब्रह्मन् दुहितृभिस्तुभ्यं विमृग्याः पतयः समाः
कश्चित् स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम् एतावतालङ्कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतेर्हेतुरसत्सु विहितो धिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः साहं भगवतो नूनं वञ्चिता मायया दृढम् यत्त्वां विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने 23. सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।